गणेशाय नमः ॐ परमात्मने नमः अथ ज्ञानयोगो नाम चतुर्थोऽध्यायः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेहमहता योगो नष्ट परन्तप स एवायं मया तेज्या योगः प्रोक्तः पुरातनः हतोऽसिमे सखा चेति रहस्यं हेतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्ममिव

यदा यदा हि धर्मस्य प्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्मकर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः देहं पुनर्जन्म नैति मामेति सोऽर्जुना नीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूतामद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या पार्थसर्वशः काक्षन्तःकर्मणां सिद्धिं रजन्त इह देवताः क्षिप्रं हिमानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि माम् विध्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले प्रहा इति मां योऽभिजानाति कर्म न सबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किम, किम कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं सहनाकर्मणो गतिः कर्मण्यकर्मयः पश्चेत् अकर्मणि च कर्मयः सबुद्धिमान्मनुष्येषु सयुक्तकृत्नकर्मकृता यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवर्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते अत सङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनेन्द्रियाण्यन्ये संयमाग्निषु जुह्वीन्विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वतिज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः होगाय यज्ञोऽस्तथा परे स्वाध्याया यज्ञनाय यज्ञाश्च यतय संचितव्रताः अपाने जुश्वति प्राणम् प्राणेपानं तथा परे प्राणापानगति रुत्वा प्राणायाम परायणाः अपरेनीयताहाराः प्राणान् प्राणेषु जुह्वति सर्वे प्येते यज्ञमिदो यज्ञ क्षपित कलमश यज्ञ शिष्टामृत भुजो या ब्रह्म सनातनम ना लोकोस्त सत्तमा एवं बहुविधा यज्ञ वितता ब्रह्मणो मुखे कर्म जान्विता सर्वान्वं ज्ञावा विमोक्षसे श्रेयां द्रव्यमयाद्ञा ज्ञानयज्ञ परंतप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धिप्रणिपातेन परिप्रश्नेन सेवया उपरीक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहः एवं याचसि पाण्डवा येन भूतान्यशेषेण द्रक्षस्यात्मन्यथोमयी अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव नृजिनं सन्तरिष्यसि यथैन्धास्य मेथोऽग्निः भस्मसात्कुरु ते अर्जुना ज्ञाननिदर्थकर्माणि भस्मसात्कुरु ते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत् स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परस्मि यतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो नस्खं संशयात्मनः योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जया तस्माज्ञानसंतस्थ ज्ञानासीनामैर संशय योगम आतिष्ठोत्ष्ठ भारत ओं तत्सद्गीतासुपनिषत्सु ब्रह्म विद्याजुन संवाद ज्ञानकम संयासो नाम चतुर्थ्याय